प्रधानमंत्री नरेंद्र मोदी अद्य नेतृवर्य सुभाषचंद्र बसोः जन्मदिवसस्य अवसरे परमवीरचक्रविजेतॄणां नामधेयेन अंडमान निकोबार द्वीपसमूह सम्बद्धानां 21 द्वीपानां नामकरणं करिष्यति। नेतृवर्यीय स्मारकस्य अपि प्रधानमन्त्रिणा करिष्यते अनावरणम्। राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य नवदेहल्यां 11 बालेभ्यः प्रधानमंत्री राष्ट्रीय बाल पुरस्कारं प्रदास्यति। प्रधानमंत्री नरेंद्र मोदी श्वः एतैः पुरस्कार विजेतृभिः सह संवादमपि करिष्यति। अद्य गुजरातस्य गांधीनगरे वाणिज्य 20 इत्यस्य समुपवेशनस्य औपचारिकम् अस्ति उद्घाटनम्। G20 इत्यस्य समूहस्य सार्धैकशततः अपि अधिकाः प्रतिनिधयः अत्र भागं गृह्णीयुः। सभायां नीतिगताः अभ्यर्थनाः सज्जीकृताः भवेयुः। कलवरी इत्यस्याः श्रेण्याः पञ्चमं जलावगाहनमयम् INS वागीर इत्याख्यं यानम् अद्य भारतीय नौसेनायां प्रवेशं प्राप्स्यति। अल्पतमसमये निर्मितम् एतद् विशेषयानम् अनेकैः उन्नतसौविध्यैः सुसज्जम् अस्ति। यूक्रेन देशं प्रति लेपर्ड टैंक इत्येतद् योद्धृवाहनस्य प्रेषणविषये जर्मनी देशः अवदत् यत् पोलैंड देशस्य अनुरोधात् परम् एतद् दातुं वयं सज्जाः अभवन्। यद्यपि जर्मनी देशः यूक्रेन देशसम्बद्धस्य आपीडस्य प्रतिरोधं कृतवान्। हॉकी विश्वकप प्रतियोगितायां भारतस्य स्वप्नः भग्नः। ह्यः न्यूजीलैंड दलेन पराजितं जातं। भारतीय दलं प्रतियोगितातः अपि बहिर्भूतम्। अभिवादये, अयमहमस्मि तेजस्। अत्र भवतां प्रियप्रेक्षकाणां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथेदानीं वार्ताः विस्तरेण। पराक्रम दिवसस्य अवसरे अद्य प्रधानमंत्री नरेंद्र मोदी अंडमान निकोबार द्वीपगते नामकरण समारोहे 11 वादने दृश्य श्रव्य तंत्रीय समुपवेशनद्वारा भागं गृह्णाति। असौ केन्द्रशासित प्रदेशस्य अंडमान निकोबार द्वीपसमूहस्य 21 बृहत्तमानां साम्प्रतं यावदेतेषां नामरहितानां द्वीपानां नामकरणं स्वातन्त्र्यस्य अमृतकाले परमवीरचक्रेण सम्मानितान् वीरसैनिकान् प्रति श्रद्धाञ्जलिरूपेण परमवीरचक्रविजेतॄणां नामधेयेन कृतमस्ति। कार्यक्रमावधौ प्रधानमंत्री नेतृवर्य सुभाषचंद्र बसु द्वीपे निर्मितस्य नेतृवर्याय समर्पितस्य राष्ट्रिय स्मारकस्य आदर्श स्वरूपस्य अपि अनावरणं करिष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य नवदेहल्यां 11 बालकेभ्यः प्रधानमंत्री राष्ट्रीय बाल पुरस्कारं प्रदास्यति। प्रधानमंत्री नरेंद्र मोदी एभिः पुरस्कार विजेतृभिः 24 दिनांके अर्थात् श्वः संवादं करिष्यति। अयं पुरस्कारः 5 वर्षात् 18 वयोवर्षीय बालेभ्यः 6 श्रेणीषु उत्कृष्ट प्रदर्शनाय प्रदीयते। आसु श्रेणीषु कला, संस्कृति, साहस, नवाचार, शिक्षा, समाजसेवा, क्रीडाः सम्मिलिताः सन्ति। प्रत्येकं विजेता पदकं 1 लक्ष रूप्यकात्मक राशिं प्रमाणपत्रं च प्राप्स्यन्ति। गुजरातस्य गांधीनगरे बिजनेस 20 इत्यस्य समुपवेशनस्य अद्य औपचारिकोद्घाटनम् अस्ति। त्रिदिवसात्मक समुपवेशने जलवायु परिवर्तन, नवाचार, वैश्विकांकिक सहयोग, वैश्विक मूल्य श्रृंखलासु चर्चाः भविष्यन्ति। उपवेशनस्य विषयः रेज इति अस्ति, यस्यार्थो वर्तते दायित्वपूर्णः, त्वरितः, नवोन्मेषी, सतत निष्पक्ष व्यापारश्च इति। G20 समवाय देशानां सार्धैक-50 अधिकाः प्रतिनिधयः उपवेशने सम्मिलिताः भवन्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अंडमान निकोबार द्वीप समूहस्य यात्रायाम् अस्ति। अद्य तत्र नेतृवर्य सुभाषचंद्र बसोः जन्मदिवसस्य आयोजनेषु गृहमंत्री भागं गृह्णीयात्। गृहमन्त्रालयो नेतृवर्यीय जन्मदिवसस्य आयोजने इवेंट वीक इत्याख्यस्य कार्यक्रमस्य आयोजनमपि कुर्वन् अस्ति।
एतस्मिन् अवसरे प्रधानमंत्री मोदी दृश्य श्रव्य तंत्रीय समुपवेशन द्वारा परमवीर चक्र विजेत्री नामधेयेन 21 द्वीपानां नामकरणं करिष्यति। कलवारी इति श्रेणी संयुतं जलावगाहनमयम् INS वागीर इति पंचमं यानम् अद्य भारतीय नौसेनायां योज्यति। इदं यानं मुम्बई नगरस्य माजागोन डॉक शिपबिल्डर्स लिमिटेड इत्यनेन निर्मितमस्ति। एतावता भारते निर्मितेषु सर्वेषु एतेषु यानेषु निर्माणक्रमे वागीर इत्यनेन न्यूनतमः समयः गृहीतः। अद्य वागीरस्य प्रवर्तनावसरे भारतीय नौसेना प्रमुखः एडमिरल इत्युपाधिभूषितः आर हरिकुमारः मुख्यः अतिथिः स्यात्। विगत वर्षस्य फरवरी मासे निर्माणपरस्य वागीरस्य समुद्र परीक्षणस्य अनन्तरं कठोर निरीक्षणं समुद्री परीक्षणं च कृतमस्ति। कलवारी वर्गस्य 4 जलावगाहनमयानि यानानि पूर्वमेव भारतीय नौसेनायां योजितानि सन्ति। भाजपादलस्य राष्ट्रियाध्यक्षः जेपी नड्डा अद्य जयपुरं गमिष्यति। असौ अद्य भाजपा प्रदेश कार्य समितेः समुपवेशनस्य समापनसत्रं प्रायः 5 वादने सायं संबोधयिष्यति। राजस्थाने निर्वाचनात्मक वर्षारम्भेन सहैव भाजपा दलं कार्यव्यापृतम् अभवत्। एतस्मिन् क्रमे ह्यः प्रदेश कार्यालये पदाधिकारिणां समीक्षा समुपवेशनम् अभवत्। एतत्काले उपवेशने प्रदेशाध्यक्षः डॉक्टर सतीश पूनिया, प्रदेश सहप्रभारी विजया रहाटकरः, प्रदेश संगठन महामंत्री चंद्रशेखरश्च उपस्थितः अभवत्। गणतंत्र दिवस पथ संचलनस्य पूर्ण परिवेशात्मकाभ्यासः अद्य नवदेहल्यां कर्तव्यपथि सम्पद्यते। देहल्यारक्षिणः संचलनस्य सुचारुतया संचालनाय व्यापक यातायात व्यवस्थाम् अकुर्वन्। पथ संचलनं प्रातः 10:30 वादनात् विजय चतुष्पथात् आरभ्य आरक्तदुर्ग प्राचीरं वर्तते। देहल्यारक्षिणः यातायात परामर्शे आह यत् आसंचालन समाप्तिं कर्तव्यपथा विजय चतुष्पथम् आरभ्य इंडिया गेट इति यावत् नास्ति किंचिदपि गमनागमनम्। अभ्यासकाले सर्वाणि मेट्रोयान संस्थात्राणि अनावृतानि सन्ति, किन्तु केन्द्रीय सचिवालयोद्योग भवन इत्येते मेट्रोयान संस्थात्रयोः आद् 12 वादनं नास्ति कस्म अपि प्रवेश निर्गमनयोर अनुमतिः। देशस्य स्वातन्त्र्ये सर्वाधिकं योगं दत्तवत्सु वीरेषु अन्यतमः नेतृवर्य सुभाष चंद्र बसुः स्वातन्त्र्यानन्तरं यावन्तम् अपि सम्मानमर्हति स्म तावन्तं न प्राप्नोत्। 14,200 वर्षात् पश्चात् मोदी प्रशासनेन अनेके बृहन्तः पदाक्षेपाः विहिताः, यैर्नूतन वंशक्रमः स्वातन्त्र्यनायकानां बलिदानम् इतोपि अधिकं ज्ञातुं शक्नुयात्। विगताष्टवर्षेषु प्रधानमंत्री न केवलं नेतृवर्यीय रिक्तजातस्य रक्षणाय कार्यं कृतवान्, अपितु तदीय विचारान् अपि नूतन वंशक्रमं प्रति आधिक्येन प्रापितवान्। प्रधानमन्त्रिणा उक्तं यत् स्वातन्त्र्य संघर्षे लक्षशः देशवासिनां तपोः अन्तर्भूतं, परन्तु तेषाम् इतिहासपरां कीर्तिमपि सीमितां कर्तुं प्रयत्नाः अभवन्। तावत् 19,200 वर्षस्य जनवरी मासस्य 23 दिनाङ्के प्रधानमन्त्रिणा देहल्याः रुक्तदुर्गे नेतृवर्याय समर्पितस्य संग्रहालयस्य उद्घाटनं कृतमासीत्। वस्तुतः नेतृवर्यस्य जन्मदिवसमेव पराक्रम दिवस नाम्ना आयोजयितुं निर्णयोऽभवत्। नेतृवर्यस्य सपादैकशततमं जन्मदिवसमाश्रित्य वर्षपर्यन्तं स्मरणाञ्जलिरूपाः कार्यक्रमाः आयोजयितुमपि निर्णयः जातः। प्रधानमन्त्रिणा उक्तं यत् नेतृवर्यः सुभाषचन्द्र यत्किमपि कर्तुं निश्चिनोति स्म तत्कर्मतः न कश्चिदपि तदीय निवारणं शक्यं भवति स्म। अद्यतन वंशक्रमे नेतृवर्य सुभाषचन्द्रस्य दृढविचारान् प्रसारयितुम् अखिल देशतः 80 बालकाः चिताः सन्ति, येभ्यो नेतृवर्यस्य सम्मानार्थं संसदः केन्द्रीय सभागारे श्रद्धांजलि समारोहे प्रतिभागं कर्तुं स्वावसरः प्रदीयमानः अस्ति। चितेषु 80 युवा बालेषु 30 बालेभ्यः हिन्द्याङ्ग्ल संस्कृत मराठी बाङ्ग्ल इत्यादिषु नाम 5 भाषासु कार्यक्रमे नेतृवर्यस्य विषये वक्तुम् अवसरः प्राप्नुयुः। कार्यक्रमस्य अनन्तरं विशेष मध्याह्नभोजनक्रमोऽपि स्यात्। प्रधानमन्त्रिणा तावत् अद्य सायं 5 वादने स्वनिवासस्थाने अपि एते 80 प्रतिभागिनः आमन्त्रिताः सन्ति।
दुर्भाग्य रहा कि आजादी के बाद देश की संस्कृति और संस्कारों के साथ ही अनेक महान व्यक्तित्वों के योगदान को मिटाने का काम किया है। स्वाधीनता संग्राम में लाखों लाख देशवासियों की तपस्या शामिल थी, लेकिन उनके इतिहास को भी सीमित करने की कोशिश की। लेकिन आज आजादी के दशकों बाद देश उन गलतियों को डंके की चोट पर सुधार रहा है, ठीक कर रहा है। भारतीय निर्वाचन आयोगः अद्य नवदेहल्यां प्रौद्योगिक्याः उपयोगस्य निर्वाचनस्य च शुचिता इत्याख्यं द्वितीयम् अन्ताराष्ट्रिय सम्मेलनम् आयोजयति। निर्वाचन आयोगेन 21-2000 वर्षस्य डिसेम्बर मासे एतस्मिन् विषये प्रथमं सम्मेलनं कृतमासीत्। तावदस्य द्विदिवसीयस्य द्वितीयस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्घाटनं मुख्य निर्वाचन आयुक्तः राजीव कुमारः करिष्यति। सम्मेलने अंगोला, अर्जेंटीना, ऑस्ट्रेलिया, क्रोएशिया, इंडोनेशिया, मॉरिशस, नेपाल, फिलीपीन्स, सूरीनाम इत्यादीनां 17 देशानां 43 प्रतिनिधयः भागं गृह्णीयुः। जर्मनी देशस्य विदेशमन्त्री पदासीना एनालेना बायरबॉक इत्येतया यूक्रेन देशं प्रति लेपर्ड टैंक प्रेषणं विषये उक्तं यत् यदि पोलैंड देशः यूक्रेन देशं प्रति एतद् योद्धयानं प्रेषयितुं सज्जः अस्ति तर्हि जर्मनी देशः तद् न स्थगयिष्यति। तथापि पोलैंड देशात् एतावता तादृशी याचना न आगता इति सा अवदत्। पूर्वं जर्मनी देशः एतानि योद्धयानानि यूक्रेन देशं प्रेषयितुं सज्जः नासीत्। तथा च जर्मनी देशः अन्येभ्यः नाटो देशेभ्यः अपि एतानि प्रेषयितुम् अनुमतिं न दत्तवान् आसीत्। खेलवार्तासु ओडिशायाम् आयोज्यमानायां FIH हॉकी विश्व चषक स्पर्धायां न्यूजीलैंड दलम् उपान्त्यचक्रे प्राविशत्। रविवासरे रात्रौ रोमाञ्चकर द्वन्द्वे न्यूजीलैंड दलं भारत दलं निर्णायकचक्रे 4 गोलकाङ्कं विरुध्य 5 गोलकाङ्कैः पराजयत्। निश्चितावधौ उभेपि दले समं गोलकाङ्कत्रयं समर्ज्य आस्ताम्। अनेन पराजयेन सहैव भारतं स्पर्धातः बहिर्भूतम्। अतः प्राक् स्पेन दलेन अपि मलेशिया दलं निर्णायकचक्रे 3 गोलकाङ्क विरुद्धं 4 गोलकाङ्कैः पराजित्य प्रागुपान्त्यचक्रे प्रविष्टवत्। आभ्यां दलाभ्यां निर्धारितकाले गोलाङ्कद्वयं समत्वमेव प्राप्तमासीत्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिर्वार्ताभिः सह पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।